मृत्युंजय महादेवाय नमः। आज आप दिव्य महामृत्युंजय कवच श्रवण करने वाले हैं, जो कि एक विशेष कवच माना जाता है घर की व्याधि को दूर करने के लिए, समस्त प्रकार की बुरी बाधाओं से सुरक्षा के लिए, रोग बाधाओं को शांत करने के लिए, ग्रह बाधा को शांत करने के लिए और दारिद्रता को दूर करने के लिए। भगवान महादेव का यह कवच जो व्यक्ति नित्य प्रतिदिन पाठन करता है या श्रवण करता है, उसके शरीर से, उसके घर से, परिवार से समस्त प्रकार की रोग बाधा दूर होना शुरू हो जाती है। लगातार इस कवच को श्रवण करने से रोग व्याधि तो शांत हो ही जाती है, साथ में भगवान भोलेनाथ मृत्युंजय महादेव की कृपा भी प्राप्त होती है, जिससे समस्त प्रकार के संकट, विघ्न, विपत्ति दूर रहते हैं, शत्रुओं के ऊपर विजय की प्राप्ति होती है। और कहा जाए कि कोई व्यक्ति असाध्य बीमारी से परेशान है, जो किसी भी तरह ठीक नहीं हो रही है, ऐसी स्थिति में महामृत्युंजय कवच को अनुष्ठानिक रूप से पाठ करना चाहिए। भगवान भोलेनाथ की कृपा से निश्चित ही उसकी समस्त प्रकार की व्याधियां दूर हो जाती हैं। चलिए श्रवण करते हैं महामृत्युंजय कवच, जो कि हमने पूर्ण 7 बार आपको श्रवण कराने के लिए उपलब्ध कराया है। भगवान भोलेनाथ का, मृत्युंजय महादेव का ध्यान करिए और लगातार पूर्ण श्रद्धा और विश्वास के साथ इस कवच को श्रवण करिए। निश्चित ही मानिए कि भोले भगवान की कृपा आपके ऊपर निश्चित ही बरसेगी और समस्त प्रकार की रोग व्याधियां आपके जीवन से दूर हो जाएगी। ॐ अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः मृत्युंजय रुद्रो देवता ॐ बीजं जूं शक्तिः शाकीलकं हौमिति तत्त्वं श्री चतुर्वर्ग फल साधनाय पाठे विनियोगः। ॐ श्री भैरव ऋषये नमः शिरसि गायत्री छन्दसे नमः मुखे मृत्युंजय रुद्रदेवतायै नमः हृदये ॐ बीजाय नमः गुह्ये जूं शक्तये नमः पादयोः सह कीलकाय नमः नाभौ हौं तत्त्वाय नमः हृदि विनियोगाय नमः सर्वाङ्गे। ध्यानम् ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाले विचित्रिते तत्रस्थं चिन्तयेत् साध्यं मृत्युप्राप्तोऽपि जीवति। स्तोत्रम् ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम श्रीशिवो वै ललाटं च ॐ हौं भ्रुवौ सदा शिवः नीलकण्ठो वतान्नेत्रे कपरदीमेव ताच्छुति त्रिलोभनो वताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभ्रदोष्ठौ मे कृत्तिकाम्बरः अनुं मे हाटकेशानु मुखं बटुकभैरवः अन्धरां काल्यमथनो गलं गणप्रियो वतु स्कन्धौ स्कन्धपिता पातु हस्तौ मे गिरिशो वतु नखान् मे गिरिजानाथः आयादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम उच्छी कुबेरवरदः आर्सौ मे मारशासनः शरभः पातु तथा नाभिशूली पृष्ठं ममावतु शिसनं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायादूरु मेन्धकघातकः जागरुको वताज्जानु जङ्घे मे कालभैरवः कुलफौ पायाज्जटाधारी पादौ मृत्युञ्जयो वतु पादादिमूर्धपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृथेश्वरः पूर्वं बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथ उत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः नैऋत्यां शम्भुराभ्यां मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा महामृत्युञ्जयश्च मां रणे राजकुले दूते विषये प्राणसंशये। जातोऽञ्जुं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोदयः सर्वदा सर्वतः पातु। ॐ जूं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवे देवाधिदैवतं यैदं च पठेन्मन्त्रं कवचं वाचयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेत् युध्यं हत्वा शत्रून् जयं लभे। जयं कृत्वा ग्रहं देवी स प्राप्स्यति सुखं पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरा। ॐ महामृत्युञ्जय कवचं सम्पूर्णम्। ॐ मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्म बन्धनैः। ॐ अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री मृत्युञ्जय रुद्रो देवता। ॐ बीजं जूं शक्तिः शाकीलकं हौमिति तत्त्वं श्री चतुर्वर्ग फल साधनाय पाठे विनियोगः। ॐ श्री भैरव ऋषये नमः शिरसि गायत्री छन्दसे नमः मुखे श्री मृत्युञ्जय रुद्रदेवतायै नमः हृदये। ॐ बीजाय नमः गुह्ये जूं शक्तये नमः पादयोः सह कीलकाय नमः नाभौ हौं तत्त्वाय नमः हृदि विनियोगाय नमः सर्वाङ्गे। ध्यानम्। ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाले विचित्रिते तत्रस्थं चिन्तयेत् साध्यं मृत्युप्राप्तोऽपि जीवति। स्तोत्रम्। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम श्रीशिवो वै ललाटं च। ॐ हौं भ्रुवौ सदा शिवः नीलकण्ठो वतान्नेत्रे कपरदीमेव ताच्छुति त्रिलोबनो वताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभ्रदोष्ठौ मे कृत्तिकाम्बरः अनुं मे हाटकेशानु मुखं बटुकभैरवः अन्धरां काल्यमथनो गलं गणप्रियो वतु स्कन्धौ स्कन्धपिता पातु हस्तौ मे गिरिशो वतु नखान् मे गिरिजानाथः आयादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम उच्छी कुबेरवरदः आर्सौ मे मारशासनः शरवः पातु तथा नाभिं शूली पृष्ठं ममावतु शिसनं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायादूरुमेन्धकघातकः जागरुको वताज्जानु जङ्घे मे कालभैरवः कुलफौ पायाज्जटाधारी पादौ मृत्युञ्जयो वतु पादादिमूर्धपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृथेश्वरः। पूर्वं बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथ उत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः नैऋत्यां शम्भुराभ्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा महामृत्युञ्जयश्च मां रणे राजकुले दूते विषये प्राणसंशये पायादों महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोदयः सर्वदा सर्वतः पातु। ॐ जूं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवे देवाधिदैवतं यैदं च पठेन्मन्त्रं कवचं वाचयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेत् युध्यं हत्वा शत्रून् जयं लभे जयं कृत्वा ग्रहं देवी प्राप्स्यति सुखं पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरा। ॐ महामृत्युञ्जय कवचं सम्पूर्णम्। ॐ मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्म बन्धनैः। अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री मृत्युञ्जय रुद्रो देवता। ॐ बीजं जूं शक्तिः शाकीलकं हौमिति तत्त्वं श्री चतुर्वर्गफल साधनाय पाठे विनियोगः। ॐ श्री भैरव ऋषये नमः शिरसि गायत्री छन्दसे नमः मुखे श्री मृत्युञ्जय रुद्रदेवतायै नमः हृदये। ॐ बीजाय नमः गुह्ये जूं शक्तये नमः पादयोः सह कीलकाय नमः नाभौ हौं तत्त्वाय नमः हृदि विनियोगाय नमः सर्वाङ्गे। ध्यानम्। ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाले विचित्रिते तत्रस्थं चिन्तयेत् साध्यं मृत्युप्राप्तोऽपि जीवति। स्तोत्रम्। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम श्रीशिवो वै ललाटं च। ॐ हौं भ्रुवौ सदा शिवः नीलकण्ठो वतान्नेत्रे कपरदीमेव ताच्छुति त्रिलोबनो वताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभ्रदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशानु मुखं बटुकभैरवः अन्धरां काल्यमथनो गलं गणप्रियो वतु स्कन्धौ स्कन्धपिता पातु हस्तौ मे गिरिशो वतु नखान् मे गिरिजानाथः आयादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम उच्छी कुबेरवरदः आर्सौ मे मारशासनः शरवः पातु तथा नाभिं शूली पृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायादूरु। धूमेन्धकघातकः जागरुको वताज्जानु जङ्घे मे कालभैरवः गुलफौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृथेश्वरः पूर्वं बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथ उत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः नैऋत्यां शम्भुराभ्यां मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा महामृत्युञ्जयश्च मां रणे राजकुले दूते विषये प्राणसंशये पायादों महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोदयः सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवे देवाधिदैवतं यैदं च पठेन्मन्त्रं कवचं वाचयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेत् युध्यं हत्वा शत्रून् जयं लभे जयं कृत्वा ग्रहं देवी स प्राप्स्यति सुखं पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरा। ॐ महामृत्युञ्जय कवचं सम्पूर्णम्। ॐ मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्म बन्धनैः। अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री मृत्युञ्जय रुद्रो देवता। ॐ बीजं जूं शक्तिः शाकीलकं हौमिति तत्त्वं श्री चतुर्वर्ग फल साधनाय पाठे विनियोगः। ॐ श्री भैरव ऋषये नमः शिरसि गायत्री छन्दसे नमः मुखे श्री मृत्युञ्जय रुद्रदेवतायै नमः हृदये। ॐ बीजाय नमः गुह्ये जूं शक्तये नमः पादयोः सह कीलकाय नमः नाभौ हौं तत्त्वाय नमः हृदि विनियोगाय नमः सर्वाङ्गे। ध्यानम् ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाले विचित्रिते तत्रस्थं चिन्तयेत् साध्यं मृत्युप्राप्तोऽपि जीवति। स्तोत्रम् ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम श्रीशिवो वै ललाटं च। ॐ हौं भ्रुवौ सदा शिवः नीलकण्ठो वतान्नेत्रे कपरदीमेव ताच्छुति त्रिलोबनो वताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभ्रदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशानु मुखं बटुकभैरवः अन्धरां काल्यमथनो कलं गणप्रियो वतु स्कन्धौ स्कन्धपिता पातु हस्तौ मे गिरिशो वतु नखान् मे गिरिजानाथः आयादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम उच्छी कुबेरवरदः पार्श्वौ मे मारशासनः शरवः पातु तथा नाभिं शूली। पृष्ठं ममावतु शिसनं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायादूरु मेन्धकघातकः जागरुकोऽवताज्जानु जङ्घे मे कालभैरवः कुलफौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृथेश्वरः पूर्वं बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथ उत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः नैऋत्यां शम्भुराभ्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा महामृत्युञ्जयश्च मां रणे राजकुले दूते विषये प्राणसंशये पायादोञ्जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोदयः सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवे देवाधिदैवतं यैदं च पठेन्मन्त्रं कवचं वाचयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेत् युध्यं हत्वा शत्रून् जयं लभे जयं कृत्वा ग्रहं देवी स प्राप्स्यति सुखं पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरा। ॐ महामृत्युञ्जय कवचं सम्पूर्णम्। ॐ मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्म बन्धनैः। अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री मृत्युञ्जय रुद्रो देवता। ॐ बीजं जूं शक्तिः शाकीलकं हौमिति तत्त्वं श्री चतुर्वर्ग फल साधनाय पाठे विनियोगः। ॐ श्री भैरव ऋषये नमः शिरसि गायत्री छन्दसे नमः मुखे श्री मृत्युञ्जय रुद्रदेवतायै नमः हृदये। ॐ बीजाय नमः गुह्ये जूं शक्तये नमः पादयोः सह कीलकाय नमः नाभौ हौं तत्त्वाय नमः हृदि विनियोगाय नमः सर्वाङ्गे। ध्यानम् ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाले विचित्रिते तत्रस्थं चिन्तयेत् साध्यं मृत्युप्राप्तोऽपि जीवति। स्तोत्रम् ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम श्रीशिवो वै ललाटं च। ॐ हौं भ्रुवौ सदा शिवः नीलकण्ठो वतान्नेत्रे कपरदीमेवताच्छुति त्रिलोबनो वताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभ्रदोष्ठौ मे कृत्तिकाम्बरः अनुं मे हाटकेशानु मुखं बटुकभैरवः अन्धरां काल्यमथनो गलं गणप्रियो वतु स्कन्धौ स्कन्धपिता पातु हस्तौ मे गिरिशोऽवतु नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम उच्छी कुबेरवरदः पार्श्वौ मे मारशासनः शरभः पातु तथा नाभिं शूली पृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायादूरु मेन्धकघातकः जागरुकोऽवताज्जानु जङ्घे मे कालभैरवः कुलफौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृथेश्वरः पूर्वं बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथ उत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः नैऋत्यां शम्भुराभ्यां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा महामृत्युञ्जयश्च मां रणे राजकुले दूते विषये प्राणसंशये पायादोञ्जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोदयः सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवे देवाधिदैवतं यैदं च पठेन्मन्त्रं कवचं वाचयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेत् युध्यं हत्वा शत्रून् जयं लभे जयं कृत्वा ग्रहं देवी स प्राप्स्यति सुखं पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरा। ॐ महामृत्युञ्जय कवचं सम्पूर्णम्। ॐ मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्म बन्धनैः। अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री मृत्युञ्जय रुद्रो देवता। ॐ बीजं जूं शक्तिः शाकीलकं हौमिति तत्त्वं श्री चतुर्वर्ग फल साधनाय पाठे विनियोगः। ॐ श्री भैरव ऋषये नमः शिरसि गायत्री छन्दसे नमः मुखे श्री मृत्युञ्जय रुद्रदेवतायै नमः हृदये। ॐ बीजाय नमः गुह्ये जूं शक्तये नमः पादयोः सह कीलकाय नमः नाभौ हौं तत्त्वाय नमः हृदि विनियोगाय नमः सर्वाङ्गे। ध्यानम् ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाले विचित्रिते तत्रस्थं चिन्तयेत् साध्यं मृत्युप्राप्तोऽपि जीवति। स्तोत्रम् ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम श्रीशिवो वै ललाटं च ॐ हौं भ्रुवौ सदा शिवः नीलकण्ठो वतान्नेत्रे कपरदीमेवताच्छुति त्रिलोबनो वताद्गण्डौ नासां मे त्रिपुरान्तकः। त्रिपुरान्तकः। मुखं पीयूषघटभ्रदोष्ठौ मे कृत्तिकाम्बरः। अनुं मे हाटकेशानु मुखं बटुकभैरवः। कन्धरां काल्यमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्धपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षी कुबेरवरदः पार्श्वौ मे मारशासनः। शरभः पातु तथा नाभिं शूली पृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायादूरू मेऽन्धकघातकः। जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः। गुल्फौ पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृथेश्वरः। पूर्वं बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथ उत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः। नैऋत्यां शम्भुराभ्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा महामृत्युञ्जयश्च मां। रणे राजकुले दूते विषये प्राणसंशये। पायादों महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोदयः। सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवे देवाधिदैवतं। यैदं च पठेन्मन्त्रं कवचं वाचयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेत् युध्यं हत्वा शत्रून् जयं लभे। जयं कृत्वा ग्रहं देवी स प्राप्स्यति सुखं पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरा। ॐ महामृत्युञ्जय कवचं सम्पूर्णम्। ॐ मृत्युञ्जय महादेव त्राहि मां शरणागतं। जन्म मृत्यु जरा व्याधि पीडितं कर्म बन्धनैः। अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री मृत्युञ्जय रुद्रो देवता। ॐ बीजं जूं शक्तिः शाकीलकं हौमिति तत्त्वं श्री चतुर्वर्गफल साधनाय पाठे विनियोगः। ॐ श्री भैरव ऋषये नमः शिरसि गायत्री छन्दसे नमः मुखे श्री मृत्युञ्जय रुद्रदेवतायै नमः हृदये। ॐ बीजाय नमः गुह्ये जूं शक्तये नमः पादयोः सह कीलकाय नमः नाभौ हौं तत्त्वाय नमः हृदि विनियोगाय नमः सर्वाङ्गे। ध्यानम् ॐ चन्द्रमण्डलमध्यगं। मध्यस्थे रुद्रमाले विचित्रिते तत्रस्थं चिन्तयेत् साध्यं मृत्यु प्राप्तोऽपि जीवति। स्तोत्रम् ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम श्रीशिवो वै ललाटं च ॐ हौं भ्रुवौ सदा शिवः नीलकण्ठो वतान्नेत्रे कपरदीमेव ताच्छुति त्रिलोबनो वताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभ्रदोष्ठौ मे कृत्तिकाम्बरः अनुं मे हाटकेशानु मुखं बटुकभैरवः अन्धरां काल्यमथनो गलं गणप्रियो वतु स्कन्धौ स्कन्धपिता पातु हस्तौ मे गिरिशो वतु नखान् मे गिरिजानाथः आयादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम उच्छी कुबेरवरदः पार्श्वौ मे मारशासनः शरभः पातु तथा नाभिं शूली पृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायादूरु मेन्धकघातकः जागरुको वताज्जानु जङ्घे मे कालभैरवः कुलफौ पायाज्जटाधारी पादौ मृत्युञ्जयो वतु पादादिमूर्धपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृथेश्वरः पूर्वं बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथ उत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः नैऋत्यां शम्भुराभ्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा महामृत्युञ्जयश्च मां रणे राजकुले दूते विषये प्राणसंशये पायादों जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोदयः सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवे देवाधिदैवतं यैदं च पठेन्मन्त्रं कवचं वाचयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेत् युध्यं हत्वा शत्रून् जयं लभे जयं कृत्वा ग्रहं देवी स प्राप्स्यति सुखं पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरा। ॐ महामृत्युञ्जय कवचं सम्पूर्णम्। ॐ मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धनैः।